अथ षोडशोऽध्यायः श्री सद्गुरुरुवाच वर्णाश्रमादिधर्मांश यथाशक्ति समाचरन् नाम संकीर्तनं कुर्यात् कृष्णस्येव कलौ युगे धर्मानुष्ठानरहितं स्वभक्तं नानुमोदते लोकनिर्वाहको विष्णुः धर्मस्य प्रभुरच्युतः तथापि जातिभेदस्तु स्वभावेन न तत्त्वतः तत्त्वज्ञानां वैष्णवानां सर्वं कृष्णमयं जगत् आसीत् ब्रह्मपुरे कश्चित् सद्गुरुर्वैष्णवोत्तमः नाम्ना वेङ्कटरामार्यो नारायणपदाश्रयः स नित्यं प्रातरुत्थाय हरेर्नामानि कीर्तयन् स्नानसन्ध्यादिकं कृत्वा तथा कृष्णप्रबोधनम् अथ नामजपं कृत्वा कीर्तयन् जगदीश्वरम् उञ्चवृत्तिं तथा कृत्वा नित्यं पूजयति प्रभु अपराह्णे प्रतिदिनं श्रीमद्भागवतं पठन् रात्रौ संकीर्तनं कृत्वा करोति शयनोत्सवं एवं भागवतं धर्मं यथाविधि समाचरन् शिष्यैर्भागवतैः सार्धं चचार भुवने गुरुः प्रतिगेहं प्रतिग्रामं राधाकल्याणवैभवं गीतगोविन्दगानेन चक्रे सद्गुरुसत्तमः शमादिगुणसम्पन्नो विरक्तो विजितेन्द्रियः गृहस्थोऽपि महाधीरो नगरोति प्रतिग्रहं कोटिमन्मथलावण्यं तप्तस्वर्णाभविग्रहं तं दृष्ट्वा मानवाः सर्वे बभूवुर्मुग्धमानसाः तस्य चात्मगुणेनैव नरेन्द्रोऽपि वशीकृतः दासो बभूव तस्यैव विरक्तस्यापि सद्गुरोः भुवने पर्यटन्नेवं कृपया सद्गुरुत्तमः कृष्णसङ्कीर्तनं चक्रे जगन्मङ्गलहेतवे तं कदाचिद्विजः कश्चित् सद्गुरुं ज्ञानिनां वरम् अपश्यन्नीचवाट्यां च कुर्वन्तं हरिकीर्तनं तत्र सर्वेऽपि चण्डाला हरिकीर्तनमोहिताः नृत्यन्तो विलुठन्तश्च चक्रुस्तत्पादसेवनं हरिनामोपदेशेन वैष्णवत्वमवाप्यते उदारगुणसम्पन्नाः पूजयामासुरादरात् तस्मात् कोपेन संयुक्तः पीडितश्चाप्यसूयया एवं वक्तुं ब्राह्मणेभ्यो ग्रामं प्राप द्विजोऽपि सः तत्रापि सद्गुरुश्रेष्ठं सेविधं ब्राह्मणोत्तमैः कीर्तयन्तं हरेर्नाम प्रसन्नवदनाम्बुजं विपञ्चिकां वादयन्तम् आसीनं मृगचर्मणि कुशलं परिपृच्छन्तं ददर्श ब्राह्मणोऽपि सः परं विस्मयमापन्नः पुलकाञ्चित विग्रहः निपत्य वादयोस्तस्य प्राह बाष्पविलोचनः ब्राह्मण उवाच भगवंस्तव बाहात्म्यं जानेऽहं सद्गुरूत्तमा तत्रापि अत्रापि सर्वत्र त्वमेवासि जगत्प्रभो द्वारवत्यां यथा कृष्णम् अपश्यते ब्रह्मनन्दनः तथा मयापि दृष्टोऽसि सर्वत्रापि जगद्गुरो
वेंकटराम उवाच विस्मयं वास्मगा विप्रा तव भक्तिर्हि कारणं नहि मे तादृशी शक्तिः केवलं मानुषोऽस्म्यहं सर्वेषामधिकारोऽस्ति नाम संकीर्तने हरेः चण्डालत्वं द्विजयत्वं वा नहि तस्य जगत्पतेः वयं सर्वेऽपि तत्पुत्राः सहि सर्वजगत्पिता रागद्वेषो विहायैव कुर्यात् संकीर्तनं हरेः न वेदैर्न च यागेन तपसा न व्रतेन च हरिः प्रीणाति भगवान् भजनेन यथा तथा अन्यधर्मेषु सर्वत्र भेदोऽस्ति श्रुतिसम्मतः किन्तु संकीर्तने विष्णुः जातिभेदो न विद्यते ब्राह्मणाः क्षत्रिया वैश्याः शूद्राणि चास्तथा स्त्रियः पशवपक्षिणश्चापि विष्णुधर्मे अधिकारिणः तस्मात् सर्वत्र सर्वैश्च कर्तव्यं हरिकीर्तनं नान्यथा पापवृत्तोऽयं कलिर्तुष्टो विनश्यति श्रीसद्गुरुरुवाच एवं सद्गुरुवक्त्राब्जे मकरन्दरसं पिबन् द्विजोऽपि भेदभावेन वर्जितो निर्मलो भवति श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा इति श्री श्रीकृष्णप्रेमि महाप्रभुविरचितायां श्रीवैष्णवसंहितायां प्रथमभागे श्रीवेङ्कटरामार्यचरितं नाम षोडशोऽध्यायः जय बोलो प्रेमी केंद्र सद्गुरुनाथ महाराज की जय।